श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं पञ्चविंशः सर्गः सबले सागरं तीर्णे रामे दशरथात्मजे अमात्यौ रावण श्रीमान् अब्रवीच्छुकसारणौ समग्रं सागरं तीर्णं दुस्तरं वानरं बलम् अभूतं पूर्वं रामेण सागरे ते सेतुबन्धनं सागरे सेतुबन्धं तं न श्रद्रुद्यां कथञ्चन श्रद्रुद्यां कथञ्चन अवश्यं चापि संख्येयं मन् तन्मय वानरं बलं भवन्तौ वानरं सैन्यं प्रविश्यानुपलक्षितौ परिमाणं च वीर्यं च ये च मुख्याः प्लवङ्गमाः मन्त्रिणी मन्त्रिणो ये च रामस्य सुग्रीवस्य च सङ्गताः ये पूर्वमभिवर्तन्ते ये च शूराः प्लवङ्गमाः स च सेतुर्यथा बद्धः सागरे सलिलर्णवे निवेशं च यथा तेषां वानराणां महात्मनां रामस्य व्यवसायं च वीर्यं मह प्रहरणानि च लक्ष्मणस्य च वीरस्य तत्त्वतो ज्ञातुमर्हतः कश्च सेनापतिस्तेषां वानराणां महात्मनां तच्च ज्ञात्वा यथा तत्त्वं शीघ्रमागन्तुमर्हतः इति प्रतिसमादिष्टौ राक्षसौ शुकसारणौ हरिरूपधरौ वीरौ प्रविष्टौ वानरं बलम् ततस्तद्वानरं सौम्य सैन्यम् अचिन्त्यं लोमहर्षणं संख्यातुं नाद्य गच्छेतां तदा तौ शुकसारणौ तत्स्थितं पर्वताग्रेषु निर्जरेषु गुहासु च समुद्रस्य च तीरेषु वनेषु च तरमाणं च तीर्णं च तर्तुकामं च सर्वशः निविष्टं निविशश्चैव भीमनादं महाबलं तद्बलार्णवमक्षोभ्यं ददृशाते निशाचरौ तौ ददर्श महातेजः परिच्छन्नौ विभीषणः आचचक्षे स रामाय गृहीत्वा शुकसागरं सारणौ तस्यैतौ राक्षसेन्द्रस्य मन्त्रिणौ शुकसारणौ लङ्काय समनुप्राप्तौ चारौ परपुरञ्जय तौ दृष्ट्वा व्यतितौ रामं निराशौ जीविते तथा कृताञ्जलिपुटौ भीतौ वचनं चेदमुचतुः आवामिहागतौ सौम्य रावण प्रतीतावुभौ प्रहितावुभौ परिज्ञातुं बलं सर्वं तदिदं रघुनन्दन तयोस्तद्वचनं श्रुत्वा रामो दशरथात्मजः अब्रवीत् प्रहसन् वाक्यं सर्वभूतहिते रतः यदि दृष्टं बलं सर्वं वयं वा सुसमाहिताः यतोक्तं वा कृतं कार्यं छन्दतः प्रतिगम्यताम् अत किञ्चित् अदृष्टं वा भूयस्तद्दृष्टुमर्हतः विभीषणो वा कांस्नेन पुनः सन्दर्शयिष्यति न चेदं ग्रहणं प्राप्य वेतव्यं जीवितं प्रति न्यस्तशास्त्रौ गृहीतौ च न दूतौ वदमर्हतः प्रच्छन्नौ च विमुच्छेमौ चारौ रात्रिचराबुभौ शत्रुपक्षस्य सततं विभीषण विकर्षिणौ प्रविश्य महतीं लङ्कां भवद्भ्यां धनदानुजः वक्तव्यो रक्षसां राजा यतोक्तं वचनं मम यद्बलं त्वं समाश्रित्य सीतां मे हृतवानसि तद्दर्शय यथा कामं ससैन्यैश्च स बान्धवः श्वः काल्ये नगरीं लङ्कां सप्रकारां सतोरणां राक्षसां च बलं पश्य शरैर्
शरैर्विध्वंसितं मया क्रोधं भीममहं मोक्षे ससैन्ये त्वयि रावण श्वः काल्ये वज्रवान् वज्रं दानवेष्विव वासवः इति प्रतिसमादिष्टौ राक्षसौ शुकसारणौ जयेति प्रतिनन् नन्द्यैनं राघवं धर्मवत्सलम् आगम्य नगरीं लङ्काम् अभ्रूतां राक्षसाधिपं विभीषण गृहीतौ तु वदार्थं राक्षसेश्वरः दृष्ट्वा धर्मात्मना मुक्तो रामेणामित तेजसा एकस्थानमता यत्र चत्वार पुरुषश्रभाः लोकपालसमाशूरा कृतास्त्रा दृढविक्रमाः रामो दाशरथि श्रीमान् लक्ष्मणश्च विभीषणः सुग्रीवश्च महातेज महेन्द्र समविक्रमः एते शक्ताः पुरीं लङ्कां सप्राकारं सतोरणाम् उत्पाट्य संक्रामयितुं सर्वे तिष्ठन्तु वानराः यादृशं तद्धि रामस्य रूपं प्रहरणानि च वदिष्यति पुरीं लङ्काम् एकस्तिष्ठन्तु ते त्रयः रामलक्ष्मण गुप्ता सा सुग्रीवेण च वाहिनी बभूव दुर्धर्षतरा संवैरपि सुरासुरैः प्रहृष्टयोधा ध्वजिनी महात्मनां वनौकसां सम्प्रति योद्धुमिच्छताम् अलं विरोधेन शमो विधीयतां प्रदीयतां दाशरथाय मैथिली इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे पञ्चविंशः सर्गः।